मार्कण्डेय उवाच नारायणपरब्रह्मं सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट्सुतानाता आत्मानं मे सदावतु देवदेवोत्तमोपायद् देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजा निरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु या तद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पटे नित्यं मृत्युं तरति निर्भयः इति मार्कण्डीयकृतं श्रीवेङ्कटेश्वरभज्रकवचस्तोत्रं सम्पूर्णं ना वीडियो कुक्ति न लैक् चेण्डि शेर् चेण्डि सब्स्क्रैब् चेण्